ॐ अस्य श्री रेणुका माता तान्त्रिकमन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्री रेणुका देवता लम्बीजं श्री रेणुका माता प्रीत्यर्थं विनियोगः। ॐ रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनेभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ पं नमः मूर्ध्नि। ॐ फं नमः दक्षिणनेत्रे। ॐ बं नमः वामनेत्रे। ॐ भं नमः दक्षिणनासापुटे। ॐ मं नमः वामनासापुटे। ॐ यं नमः दक्षिणकर्णे। ॐ रं नमः वामकर्णे। ॐ लं नमः मुखे। ॐ वं नमः गुह्ये। ॐ भूर्भुवस्सवः श्रीरेणुकादेव्यै नमः सर्वाङ्गे। श्रीदेव्युवाच जमदग्निप्रियां देवीं रेणुकामेकमातरं सर्वारम्भे प्रसीदत्वं नमामि कुलदेवताम्। अशक्तानां प्रकारो वै कथ्यतां मम शङ्कर। पुरष्टरकालेषु का वा कार्या क्रिया परा। श्रीशङ्कर उवाच विना जपं विना दानं विना होमं महेश्वरे। रेणुकामन्त्रसिद्धिः स्यात् नित्यं कवचपाठतः। त्रैलोक्यं विजयं नाम कवचं परमाद्भुतं। सर्वसिद्धिकरं लोके सर्वराजवशङ्करं। डाकिनी भूतवेताल ब्रह्मराक्षसनाशनं। पुरा देवासुरे युद्धे माहिषे लोकविग्रहे। ब्रह्मणा निर्मता रक्षा साधकानां सुखाय च। मन्त्रवीर्यं समुपेतं भूतापस्मारनाशनं। सर्वदेवस्य विजये सिद्धे खेचरसिद्धये। दिवारात्रमधितं स्यात् रेणुकाकवचं प्रिये। वने राजगृहे युद्धे ब्रह्मराक्षसङ्कुले। बन्धने गमने चैव कर्मणि राजसङ्कटे। कवचास्मरणादेव सर्वं कल्याणमश्नुते। रेणुकाया महादेव्या कवचं शृणु पार्वती। यस्य स्मरणमात्रेण धर्मकामार्थभाजनं। रेणुकाकवचस्य स्यात् ऋषिर्ब्रह्मा विधीयते। छन्दचित्रा उभयं प्रोक्तं देवता रेणुका स्मृता। पृथिवी बीजं रमा शक्ति पुरुषार्थचतुष्टयं। विनियोगो महाशानि तदा काले प्रकर्तितः। ध्यात्वा देवीं महामायां जगन्मातरमम्बिकां। पूर्वकुम्भसमायुक्तां मुक्ताहारविराजितां। सर्वालङ्कारसमायुक्तां स्वर्णसिंहासनस्थितां। मस्तके गुरुपादाब्जं प्रणम्यं कवचं पठेत्। इन्द्रो मां रक्षतु प्राच्यां वह्ने वह्नि सुरेश्वरे। याम्यां समयदा पातु नैऋत्यां निर्ऋतिस्तथा। पश्चिमे वरुणः पातु वायव्ये वायुदेवता। धनश्चोत्तरजय पातु ईशान्यामीश्वरो विभुः। ऊर्ध्वं ब्रह्मा सदा पातु अन्धेदः सदावतु। पञ्चाग्दो महेश्चन्द्र वामकर्णे दशभूषितः। प्रणमं पुटितं कृत्वा तत्कृत्वा प्रणमं पुनः। समुच्चार्य ततो देवी कवचं प्रपटे तथा। ब्रह्माणि मे शिरः पातु पातु नेत्रे पातु महेश्वरे। वैष्णवी नासिकायुग्मं कर्णयो कर्णवासिनी। कण्ठं मातु महालक्ष्मीर्हृदयं चण्डभैरवे। बाहु मे बगला पातु करो महिषमर्दिनी। कराङ्गुली केशेषु नाभिं मे चर्चिकावतु। गुह्यं गुह्येश्वरी पातु उरपातु महामतिः। जानुनी जननी रागा। गुल्फयोर्नारसिंहिका। वसुन्धरा सदा पातो पायात् पादाङ्गुलेषु च। रोमकोशोतमेजमञ्जा रक्तमांस्थितखण्डिके। रेणुका जननी पातु महापुरवासिनी। रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु। पूर्वं बीजं समुच्चार्य सम्पुटक्रमयो गतः। मुद्रावध्या महेशानि गोलं न्यासं समाचरेत्। ब्रह्माणि ब्रह्मभागे च शिरोधरणिधारिणी। रक्ष रक्ष महेशानि सदा मां पाहि पार्वती। भैरवी त्रिपुरा बाला वज्रा मे तारिणी परा। रक्ष रक्ष महेशानि सदा मां पाहि पार्वती। येषा मङ्गल सदा पातु पार्वती हरवल्लभा। महिषासुरहन्त्रे च विधातृवरदायिनी। मस्तके पातु मे नित्यं महाकाली प्रसीदतु। आकाशे ताडका पातु पाताले वह्निवासिनी। वामदक्षिणयोश्चापि कालिका च करालिका। धनुर्बाणधरा चैव खट्वखट्वाङ्गधारिणी। सर्वाङ्गमे सदा पातु रेणुका वरदायिनी। राम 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 रेणुके मातर भार्गवोद्धारकारिणी। राजराजकुलोद्भूते संग्रामे शत्रुसङ्कटे। जालप्यापे व्याघ्रभये तथा राजभये च। श्मशाने सङ्कटे घोरे पाहि मां परमेश्वरे। रूपं देहि यशो देहि द्विषतां नाशमेव च। प्रसादस्वाच्छुभो मातर वरदा रेणुके भव। ऐं महेशी महेश्वरी चण्डी मे भुजङ्गधारिणी शङ्खपालिके। कनककुण्डलमण्डलभाजने वपुरेदं च पूनाहि महेश्वरे। इदं कवचं देव्या रेणुकाया महेश्वरे। त्रिकालं यः पठेन्नित्यं तस्य सिद्धिः प्रजायते। ग्रहे करचन्द्रस्य च्युतिर्पूर्वमुपोषितः। शतत्रयावृत्तिरपाठान् मन्त्रसिद्धिः प्रजायते। नदी सङ्गमासाद्य नाभिमात्रोदकस्थितः। रविमण्डलमुद्वीक्ष्य जले तत्र सितां शिवां। विचिन्तमण्डले देवी कार्ये सिद्धिर्भवेद् ध्रुवं। घटं च प्रतिष्ठाप्य विभूतिस्तत्र वेशतेद। दीपं सरशपतैलेन कवचं त्रिः पठेत्तदा। भूतप्रेतपिशाचाक्ष डाकिन्यो यातु धानिका। सर्वते नाशमं यान्ति कवचस्मरणत्प्रिये। धनधान्यं यशो मेधां यत्किञ्चिद् मनसेप्सितं। कवचं स्मरणादेव सर्वमाप्नोति नित्यशः। सर्वमाप्नोति नित्यशः। ॐ नमः इति। ॐ अस्य श्री रेणुका माता तान्त्रिकमन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीरेणुका देवता लम्बीजं श्रीरेणुका माता प्रीत्यर्थं विनियोगः। ॐ रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनेभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ पं नमः मूर्ध्नि। ॐ फं नमः दक्षिणनेत्रे। ॐ बं नमः वामनेत्रे। ॐ भं नमः दक्षिणनासापुटे। ॐ मं नमः वामनासापुटे। ॐ यं नमः दक्षिणकर्णे। ॐ रं नमः वामकर्णे। ॐ लं नमः मुखे। ॐ वं नमः गुह्ये। ॐ भूर्भुवस्सवः श्रीरेणुकादेव्यै नमः सर्वाङ्गे। श्रीदेव्युवाच जमदग्निप्रियां देवीं रेणुकामेकमातरं सर्वारम्भे प्रसीदत्वं नमामि कुलदेवताम्। अशक्तानां प्रकारो वै कथ्यतां मम शङ्कर। पुरष्टरकालेषु का वा कार्या क्रिया परा। श्रीशङ्कर उवाच। विना जपं विना दानं विना होमं महेश्वरे रेणुकामन्त्रसिद्धिः स्यात् नित्यं कवचपाठतः। त्रैलोक्यं विजयं नाम कवचं परमाद्भुतं सर्वसिद्धिकरं लोके सर्वराजवशङ्करं। डाकिनी भूतवेताल ब्रह्मराक्षसनाशनं पुरा देवासुरे युद्धे माहिषे लोकविग्रहे ब्रह्मणा निर्मता रक्षा साधकानां सुखाय च मन्त्रवीर्यं समुपेतं भूतापस्मारनाशनं। सर्वदेवस्य विजये सिद्धे खेचरसिद्धये दिवारात्रमधितं स्यात् रेणुकाकवचं प्रिये। वने राजगृहे युद्धे ब्रह्मराक्षसङ्कुले बन्धने गमने चैव कर्मणि राजसङ्कटे कवचास्मरणादेव सर्वं कल्याणमश्नुते। रेणुकाया महादेव्या कवचं शृणु पार्वती। यस्य स्मरणमात्रेण धर्मकामार्थभाजनं रेणुकाकवचस्य स्यात् ऋषिर्ब्रह्मा विधीयते। छन्दचित्रा उभयं प्रोक्तं देवता रेणुका स्मृता। पृथिवी बीजं रमाशक्ति पुरुषार्थचतुष्टयं विनियोगो महाशानि तदा काले प्रकर्तितः। ध्यात्वा देवीं महामायां जगन्मातरमम्बिकां पूर्वकुम्भसमायुक्तां मुक्ताहारविराजितां सर्वालङ्कारसमायुक्तां स्वर्णसिंहासनस्थितां मस्तके गुरुपादाब्जं प्रणम्यं कवचं पठेत्। इन्द्रो मां रक्षतु प्राच्यां वह्ने वह्नि सुरेश्वरे याम्यां समयदा पातु नैऋत्यां निरृतिस्तथा पश्चिमे वरुणः पातु वायव्ये वायुदेवता धनष्टोत्तरजय पातु ईशान्यामीश्वरो विभुः। ऊर्ध्वं ब्रह्मा सदा पातु अन्धेदः सदावतु। पञ्चाग्दो महेश्चन्द्र वामकर्णे दशभूषितः प्रणमं पुटितं कृत्वा तत्कृत्वा प्रणमं पुनः समुच्चार्य ततो देवी कवचं प्रपठे तथा। ब्रह्माणि मे शिरः पातु पातु नेत्रे पातु महेश्वरे वैष्णवी नासिकायुग्मं कर्णयो कर्णवासिनी कण्ठं मातु महालक्ष्मीर्हृदयं चण्डभैरवे बाहु मे बगला पातु करो महिषमर्दिनी कराङ्गुली केशेषु नाभिं मे चर्चिकावतु गुह्यं गुह्येश्वरी पातु उरपातु महामतिः। जानुनी जननी रागा गुल्फयोर्नारसिंहिका वसुन्धरा सदा पातु पायात् पादाङ्गुलेषु च। रोमकुशुतमेजमञ्जा रक्तमांस्थितखण्डिके रेणुका जननी पातु महापुरवासिनी। रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु पूर्वं बीजं समुच्चार्य सम्पुटक्रमयो गतः। मुद्रावध्या महेशानि गोलं न्यासं समाचरेत्। ब्रह्माणि ब्रह्मभागे च शिरोधरणिधारिणी रक्ष रक्ष महेशानि सदा मां पाहि पार्वती। भैरवी त्रिपुरा बाला वज्रा मे तारिणी परा रक्ष रक्ष महेशानि सदा मां पाहि पार्वती। येषा मङ्गल सदा पातु पार्वती हरवल्लभा महिषासुरहन्त्रे च विधातृवरदायिनी। मस्तके पातु मे नित्यं महाकाली प्रसीदतु। आकाशे ताडका पातु पाताले वह्निवासिनी वामदक्षिणयोश्चापि कालिका च करालिका। धनुर्बाणधरा चैव खट्वखट्वाङ्गधारिणी सर्वाङ्गमे सदा पातु रेणुका वरदायिनी। राम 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 रेणुके मातर भार्गवोद्धारकारिणी। राजराजकुलोद्भूते संग्रामे शत्रुसङ्कटे जालप्यापे व्याघ्रभये तथा राजभये च श्मशाने सङ्कटे घोरे पाहि मां परमेश्वरे। रूपं देहि यशो देहि द्विषतां नाशमेव च। प्रसादस्वाच्छुभो मातर वरदारेणुके भव। ऐं महेशी महेश्वरी चण्डी मे भुजङ्गधारिणी शङ्खपालिके कनककुण्डलमण्डलभाजने वपुरेदं च पूनाहि महेश्वरे। इदं कवचं देव्या रेणुकाया महेश्वरे। त्रिकालं यः पठेन्नित्यं तस्य सिद्धिः प्रजायते। ग्रहे करचन्द्रस्य च्युतिर्पूर्वमुपोषितः। शतत्रयावृत्तिरपाठान् मन्त्रसिद्धिः प्रजायते। नदी सङ्गमासाद्य नाभिमात्रोदकस्थितः। रविमण्डलमुद्वीक्ष्य जले तत्र सितां शिवां। विचिन्तमण्डले देवी कार्ये सिद्धिर्भवेद् ध्रुवं। घटं च प्रतिष्ठाप्य विभूतिस्तत्र वेशतेद। दीपं सरशपतेलेन कवचं त्रिः पठेत्तदा। भूतप्रेतपिशाचाक्ष डाकिन्यो यातु धानिका। सर्वते नाशमं यान्ति कवचस्मरणत्प्रिये। धनधान्यं यशो मेधां यत्किञ्चिद् मनसेप्सितं। कवचं स्मरणादेव सर्वमाप्नोति नित्यशः। सर्वमाप्नोति नित्यशः। ॐ नमः इति। ॐ अस्य श्री रेणुका माता तान्त्रिकमन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीरेणुका देवता लम्बीजं श्रीरेणुका माता प्रीत्यर्थं विनियोगः। ॐ रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनेभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ पं नमः मूर्ध्नि। ॐ फं नमः दक्षिणनेत्रे। ॐ बं नमः वामनेत्रे। ॐ भं नमः दक्षिणनासापुटे। ॐ मं नमः वामनासापुटे। ॐ यं नमः दक्षिणकर्णे। ॐ रं नमः वामकर्णे। ॐ लं नमः मुखे। ॐ वं नमः गुह्ये। ॐ भूर्भुवस्सवः श्रीरेणुकादेव्यै नमः सर्वाङ्गे। श्रीदेव्युवाच जमदग्निप्रियां देवीं रेणुकामेकमातरं सर्वारम्भे प्रसीदत्वं नमामि कुलदेवताम्। अशक्तानां प्रकारो वै कथ्यतां मम शङ्कर। पुरष्टरकालेषु का वा कार्या क्रिया परा। श्रीशङ्कर उवाच विना जपं विना दानं विना होमं महेश्वरे। रेणुकामन्त्रसिद्धिः स्यात् नित्यं कवचपाठतः। त्रैलोक्यं विजयं नाम कवचं परमाद्भुतं। सर्वसिद्धिकरं लोके सर्वराजवशङ्करं। डाकिनी भूतवेताल ब्रह्मराक्षसनाशनं। पुरा देवासुरे युद्धे माहिषे लोकविग्रहे। ब्रह्मणा निर्मता रक्षा साधकानां सुखाय च। मन्त्रवीर्यं समुपेतं भूतापस्मारनाशनं। सर्वदेवस्य विजये सिद्धे खेचरसिद्धये। दिवारात्रमधितं स्यात् रेणुकाकवचं प्रिये। वने राजगृहे युद्धे ब्रह्मराक्षसङ्कुले। बन्धने गमने चैव कर्मणि राजसङ्कटे। कवचास्मरणादेव सर्वं कल्याणमश्नुते। रेणुकाया महादेव्या कवचं शृणु पार्वती। यस्य स्मरणमात्रेण धर्मकामार्थभाजनं। रेणुका कवचस्य स्यात् ऋषिर्ब्रह्मा विधीयते। छन्दचित्रा उभयं प्रोक्तं देवता रेणुका स्मृता। पृथिवी बीजं रमा शक्ति पुरुषार्थचतुष्टयं। विनियोगो महाशानि तदा काले प्रकर्तितः। ध्यात्वा देवीं महामायां जगन्मातरमम्बिका पूर्वकुम्भसमायुक्ता मुक्ताहारविराजिता सर्वालङ्कारसमायुक्ता स्वर्णसिंहासनस्थिता। मस्तके गुरुपादाब्जं प्रणम्यं कवचं पठेत्। इन्द्रो मां रक्षतु प्राच्यां वह्ने वह्नि सुरेश्वरे। याम्यां समयदा पातु नैऋत्यां निर्ऋतिस्तथा पश्चिमे वरुणः पातु वायव्ये वायुदेवता। धनष्टोत्तरजय पातु ईशान्यामीश्वरो विभुः। ऊर्ध्वं ब्रह्मा सदा पातु अन्धेदः सदावतु। पञ्चाग्दो महेश्चन्द्र वामकर्णे दशभूषितः। प्रणमं पुटितं कृत्वा तत्कृत्वा प्रणमं पुनः। समुच्चार्य ततो देवी कवचं प्रपटे तथा। ब्रह्माणि मे शिरः पातु पातु नेत्रे पातु महेश्वरे। वैष्णवी नासिकायुग्मं कर्णयो कर्णवासिनी। कण्ठं मातु महालक्ष्मीर्हृदयं चण्डभैरवे। बाहु मे बगला पातु करो महिषमर्दिनी। कराङ्गुली केशेषु नाभिं मे चर्चिकावतु। गुह्यं गुह्येश्वरी पातु उरपातु महामतिः। जानुनी जननी रागा गुल्फयोर्नारसिंहिका। वसुन्धरा सदा पातु पायात् पादाङ्गुलेषु च। रोमकोशोतमेजमञ्जा रक्तमांस्थितखण्डिके। रेणुका जननी पातु महापुरवासिनी। रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु। पूर्वं बीजं समुच्चार्य सम्पुटक्रमयो गतः। मुद्रावध्या महेशानि गोलं न्यासं समाचरेत्। ब्रह्माणि ब्रह्मभागे च शिरोधरणिधारिणी। रक्ष रक्ष महेशानि सदा मां पाहि पार्वती। भैरवी त्रिपुरा बाला वज्रा मे तारिणी परा। रक्ष रक्ष महेशानि सदा मां पाहि पार्वती। येषा मङ्गल सदा पातु पार्वती हरवल्लभा। महिषासुरहन्त्रे च विधातृवरदायिनी। मस्तके पातु मे नित्यं महाकाली प्रसीदतु। आकाशे ताडका पातु पाताले वह्निवासिनी। वामदक्षिणयोश्चापि कालिका च करालिका। धनुर्बाणधरा चैव खट्वखट्वाङ्गधारिणी। सर्वाङ्गमे सदा पातु रेणुका वरदायिनी। राम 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 रेणुके मातर भार्गवोद्धारकारिणी। राजराजकुलोद्भूते सङ्ग्रामे शत्रुसङ्कटे। जालप्यापे व्याघ्रभये तथा राजभये च। श्मशाने सङ्कटे घोरे पाहि मां परमेश्वरे। रूपं देहि यशो देहि द्विषतां नाशमेव च। प्रसादस्वाच्छुभो मातर वरदा रेणुके भव। ऐं महेशी महेश्वरी चण्डि मे भुजङ्गधारिणी शङ्खपालिके। कनककुण्डलमण्डलभाजने वपुरेदं च पूनाहि महेश्वरे। इदं कवचं देव्या रेणुकाया महेश्वरे। त्रिकालं यः पठेन्नित्यं तस्य सिद्धिः प्रजायते। ग्रहे करचन्द्रस्य च्युतिर्पूर्वमुपोषितः। शतत्रयावृत्तिर्पाठान् मन्त्रसिद्धिः प्रजायते। नदी सङ्गमासाद्य नाभिमात्रोदकस्थितः। रविमण्डलमुद्वीक्ष्य जले तत्र सितां शिवां। विचिन्तमण्डले देवी कार्ये सिद्धिर्भवेद् ध्रुवं। घटं च प्रतिष्ठाप्य विभूतिस्तत्र वेशतेद। दीपं सरशपतैलेन कवचं त्रिः पठेत्तदा। भूतप्रेतपिशाचाक्ष डाकिन्यो यातु धानिका। सर्वते नाशमं यान्ति कवचस्मरणत्प्रिये। धनधान्यं यशो मेधां यत्किञ्चिद् मनसेप्सितं। कवचं स्मरणादेव सर्वमाप्नोति नित्यशः। सर्वमाप्नोति नित्यशः। ॐ नमः इति। ॐ अस्य श्री रेणुका माता तान्त्रिकमन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः। श्रीरेणुका देवता। लम्बीजं श्रीरेणुका माता प्रीत्यर्थं विनियोगः। ॐ रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनेभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ पं नमः मूर्ध्नि। ॐ फं नमः दक्षिणनेत्रे। ॐ बं नमः वामनेत्रे। ॐ भं नमः दक्षिणनासापुटे। ॐ मं नमः वामनासापुटे। ॐ यं नमः दक्षिणकर्णे। ॐ रं नमः वामकर्णे। ॐ लं नमः मुखे। ॐ वं नमः गुह्ये। ॐ भूर्भुवस्सवः श्रीरेणुकादेव्यै नमः सर्वाङ्गे। श्रीदेव्युवाच जमदग्निप्रियां देवीं रेणुकामेकमातरं सर्वारम्भे प्रसीदत्वं नमामि कुलदेवताम्। अशक्तानां प्रकारो वै कथ्यतां मम शङ्कर। पुरष्टरकालेषु का वा कार्या क्रिया परा। श्रीशङ्कर उवाच विना जपं विना दानं विना होमं महेश्वरे। रेणुकामन्त्रसिद्धिः स्यात् नित्यं कवचपाठतः। त्रैलोक्यं विजयं नाम कवचं परमाद्भुतं। सर्वसिद्धिकरं लोके सर्वराजवशङ्करं। डाकिनी भूतवेताल ब्रह्मराक्षसनाशनं। पुरा देवासुरे युद्धे माहिषे लोकविग्रहे। ब्रह्मणा निर्मता रक्षा साधकानां सुखाय च। मन्त्रवीर्यं समुपेतं भूतापस्मारनाशनं। सर्वदेवस्य विजये सिद्धे खेचरसिद्धये। दिवारात्रमधितं स्यात् रेणुका कवचं प्रिये। वने राजगृहे युद्धे ब्रह्मराक्षसङ्कुले। बन्धने गमने चैव कर्मणि राजसङ्कटे। कवचास्मरणादेव सर्वं कल्याणमश्नुते। रेणुकाया महादेव्या कवचं शृणु पार्वती। यस्य स्मरणमात्रेण धर्मकामार्थभाजनं। रेणुका कवचस्य स्यात् ऋषिर्ब्रह्मा विधीयते। छन्दचित्रा उभयं प्रोक्तं देवता रेणुका स्मृता। पृथिवी बीजं रमा शक्ति पुरुषार्थचतुष्टयं। विनियोगो महाशानि तदा काले प्रकर्तितः। ध्यात्वा देवीं महामायां जगन्मातरमम्बिकां। पूर्वकुम्भसमायुक्तां मुक्ताहारविराजितां। सर्वालङ्कारसमायुक्तां स्वर्णसिंहासनस्थितां। मस्तके गुरुपादाब्जं प्रणम्यं कवचं पठेत्। इन्द्रो मां रक्षतु प्राच्यां वह्ने वह्नि सुरेश्वरे। याम्यां समयदा पातु नैऋत्यां निरृतिस्तथा। पश्चिमे वरुणः पातु वायव्ये वायुदेवता। धनश्चोत्तरजय पातु ईशान्यामीश्वरो विभुः। ऊर्ध्वं ब्रह्मा सदा पातु अन्धेदः सदावतु। पञ्चाग्दो महेश्चन्द्र वामकर्णे दशभूषितः। प्रणमं पुटितं कृत्वा तत्कृत्वा प्रणमं पुनः। समुच्चार्य ततो देवी कवचं प्रपठे तथा। ब्रह्माणि मे शिरः पातु पातु नेत्रे पातु महेश्वरे। वैष्णवी नासिकायुग्मं कर्णयो कर्णवासिनी। कण्ठं मातु महालक्ष्मीर्हृदयं चण्डभैरवे। बाहु मे बगला पातु करो महिषमर्दिनी। कराङ्गुली केशेषु नाभिं मे चर्चिकावतु। गुह्यं गुह्येश्वरी पातु उरपातु महामतिः। जानुनी जननी रागा गुल्फयोर्नारसिंहिका। वसुन्धरा सदा पातु पायात् पादाङ्गुलेषु च। रोमकोशोतमेजमञ्जा रक्तमांस्थितखण्डिके। रेणुका जननी पातु महापुरवासिनी। रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु। पूर्वं बीजं समुच्चार्य सम्पुटक्रमयो गतः। मुद्रावध्या महेशानि गोलं न्यासं समाचरेत्। ब्रह्माणि ब्रह्मभागे च शिरोधरणिधारिणी। रक्ष रक्ष महेशानि सदा मां पाहि पार्वती। भैरवी त्रिपुरा बाला वज्रा मे तारिणी परा। रक्ष रक्ष महेशानि सदा मां पाहि पार्वती। येषा मङ्गल सदा पातु पार्वती हरवल्लभा। महिषासुरहन्त्रे च विधातृवरदायिनी। मस्तके पातु मे नित्यं महाकाली प्रसीदतु। आकाशे ताडका पातु पाताले वह्निवासिनी। वामदक्षिणयोश्चापि कालिका च करालिका। धनुर्बाणधरा चैव खट्वखट्वाङ्गधारिणी। सर्वाङ्गमे सदा पातु रेणुका वरदायिनी। राम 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 रेणुके मातर भार्गवोद्धारकारिणी। राजराजकुलोद्भूते संग्रामे शत्रुसङ्कटे। जालप्यापे व्याघ्रभये तथा राजभये च। श्मशाने सङ्कटे घोरे पाहि मां परमेश्वरे। रूपं देहि यशो देहि द्विषतां नाशमेव च। प्रसादस्वाच्छुभो मातर वरदा रेणुके भव। ऐं महेशी महेश्वरी चण्डी मे भुजङ्गधारिणी शङ्खपालिके। कनककुण्डलमण्डलभाजने वपुरेदं च पूनाहि महेश्वरे। इदं कवचं देव्या रेणुकाया महेश्वरे। त्रिकालं यः पठेन्नित्यं तस्य सिद्धिः प्रजायते। ग्रहे करचन्द्रस्य च्युतिर्पूर्वमुपोषितः। शतत्रयावृत्तिर्पाठान् मन्त्रसिद्धिः प्रजायते। नदी सङ्गमासाद्य नाभिमात्रोदकस्थितः। रविमण्डलमुद्वीक्ष्य जले तत्र सितां शिवां। विचिन्तमण्डले देवी कार्ये सिद्धिर्भवेद् ध्रुवं। घटं च प्रतिष्ठाप्य विभूतिस्तत्र वेशतेद। दीपं सरशपतैलेन कवचं त्रिः पठेत्तदा। भूतप्रेतपिशाचाक्ष डाकिन्यो यातु धानिका। सर्वते नाशमं यान्ति कवचस्मरणत्प्रिये। धनधान्यं यशो मेधां यत्किञ्चिद् मनसेप्सितं। कवचं स्मरणादेव सर्वमाप्नोति नित्यशः। सर्वमाप्नोति नित्यशः। ॐ नमः इति। ॐ अस्य श्री रेणुका माता तान्त्रिकमन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीरेणुका देवता लम्बीजं श्रीरेणुका माता प्रीत्यर्थं विनियोगः। ॐ रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनेभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ पं नमः मूर्ध्नि। ॐ फं नमः दक्षिणनेत्रे। ॐ बं नमः वामनेत्रे। ॐ भं नमः दक्षिणनासापुटे। ॐ मं नमः वामनासापुटे। ॐ यं नमः दक्षिणकर्णे। ॐ रं नमः वामकर्णे। ॐ लं नमः मुखे। ॐ वं नमः गुह्ये। ॐ भूर्भुवस्सवः श्रीरेणुकादेव्यै नमः सर्वाङ्गे। श्रीदेव्युवाच जमदग्निप्रियां देवीं रेणुकामेकमातरं सर्वारम्भे प्रसीदत्वं नमामि कुलदेवताम्। अशक्तानां प्रकारो वै कथ्यतां मम शङ्कर। पुरश्चरकालेषु का वा कार्या क्रिया परा। श्रीशङ्कर उवाच विना जपं विना दानं विना होमं महेश्वरे। रेणुका मन्त्रसिद्धिः स्यात् नित्यं कवचपाठतः। त्रैलोक्यं विजयं नाम कवचं परमाद्भुतं सर्वसिद्धिकरं लोके सर्वराजवशङ्करं डाकिनी भूतवेताल ब्रह्मराक्षसनाशनं पुरा देवासुरे युद्धे माहिषे लोकविग्रहे ब्रह्मणा निर्मता रक्षा साधकानां सुखाय च मन्त्रवीर्यं समुपेतं भूतापस्मारनाशनं सर्वदेवस्य विजये सिद्धे खेचरसिद्धये दिवारात्रमधितं स्यात् रेणुकाकवचं प्रिये वने राजगृहे युद्धे ब्रह्मराक्षसङ्कुले बन्धने गमने चैव कर्मणि राजसङ्कटे कवचास्मरणादेव सर्वं कल्याणमश्नुते। रेणुकाया महादेव्या कवचं शृणु पार्वती यस्य स्मरणमात्रेण धर्मकामार्थभाजनं रेणुका कवचस्य स्यात् ऋषिर्ब्रह्मा विधीयते। छन्दचित्रा उभयं प्रोक्तं देवता रेणुका स्मृता पृथिवी बीजं रमाशक्ति पुरुषार्थचतुष्टयं विनियोगो महाशानि तदा काले प्रकर्तितः। ध्यात्वा देवीं महामायां जगन्मातरमम्बिकां पूर्वकुम्भसमायुक्तां मुक्ताहारविराजितां सर्वालङ्कारसमायुक्तां स्वर्णसिंहासनस्थितां मस्तके गुरुपादाब्जं प्रणम्यं कवचं पठेत्। इन्द्रो मां रक्षतु प्राच्यां वह्ने वह्नि सुरेश्वरे यां यां समयदा पातु नैऋत्यां निर्ऋतिस्तथा पश्चिमे वरुणः पातु वायव्ये वायुदेवता धनष्टोत्तरजय पातु ईशान्यामीश्वरो विभुः। ऊर्ध्वं ब्रह्मा सदा पातु अन्धेदः सदावतु पञ्चाग्दो महेश्चन्द्र वामकर्णे दशभूषितः। प्रणमं पुटितं कृत्वा तत्कृत्वा प्रणमं पुनः समुच्चार्य ततो देवी कवचं प्रपटे तथा। ब्रह्माणि मे शिरः पातु पातु नेत्रे पातु महेश्वरे वैष्णवी नासिकायुग्मं कर्णयो कर्णवासिनी कण्ठं मातु महालक्ष्मीर्हृदयं चण्डभैरवे बाहु मे बगला पातु करो महिषमर्दिनी कराङ्गुली केशेषु नाभिं मे चर्चिकावतु गुह्यं गुह्येश्वरी पातु उरपातु महामतिः। जानुनी जननी रागा गुल्फयोर्नारसिंहिका वसुन्धरा सदा पातु पायात् पादाङ्गुलेषु च। रोमकुशुतमेजमञ्जा रक्तमांस्थितखण्डिके रेणुका जननी पातु महापुरवासिनी। रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु पूर्वं बीजं समुच्चार्य सम्पुटक्रमयो गतः। मुद्रावध्या महेशानि गोलं न्यासं समाचरेद। ब्रह्माणि ब्रह्मभागे च शिरोधरणिधारिणी रक्ष रक्ष महेशानि सदा मां पाहि पार्वती। भैरवी त्रिपुरा बाला वज्रा मे तारिणी परा रक्ष रक्ष महेशानि सदा मां पाहि पार्वती। येषा मङ्गल सदा पातु पार्वती हरवल्लभा महिषासुरहन्त्रे च विधातृवरदायिनी। मस्तके पातु मे नित्यं महाकाली प्रसीदतु। आकाशे ताडका पातु पाताले वह्निवासिनी वामदक्षिणयोश्चापि कालिका च करालिका। धनुर्बाणधरा चैव खट्वखट्वाङ्गधारिणी सर्वाङ्गमे सदा पातु रेणुका वरदायिनी। राम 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 रेणुके मातर भार्गवोद्धारकारिणी। राजराजकुलोद्भूते संग्रामे शत्रुसङ्कटे जालप्यापे व्याघ्रभये तथा राजभये च श्मशाने सङ्कटे घोरे पाहि मां परमेश्वरे। रूपं देहि यशो देहि द्विषतां नाशमेव च प्रसादस्वाच्छुभो मातर वरदा रेणुके भव। ऐं महेशी महेश्वरी चण्डी मे। भुजङ्गधारिणी शङ्खपालिके कनककुण्डलमण्डलभाजने वपुरेदं च पूनाहि महेश्वरे। इदं कवचं देव्या रेणुकाया महेश्वरे त्रिकालं यः पठेन्नित्यं तस्य सिद्धिः प्रजायते। ग्रहे करचन्द्रस्य च्युतिर्पूर्वमुपोषितः शतत्रयावृत्तिरपाठान् मन्त्रसिद्धिः प्रजायते। नदी सङ्गमासाद्य नाभिमात्रोदकस्थितः रविमण्डलमुद्वीक्ष्य जले तत्र सितां शिवां विचिन्तमण्डले देवी कार्ये सिद्धिर्भवेद् ध्रुवं। घटं च प्रतिष्ठाप्य विभूतिस्तत्र वेशतेद। दीपं सरशपतेलेन कवचं त्रिः पठेत्तदा। भूतप्रेतपिशाचाक्ष डाकिन्यो यातु धानिका सर्वते नाशमं यान्ति कवचस्मरणप्रिये। धनधान्यं यशो मेधां यत्किञ्चिद् मनसेप्सितं कवचं स्मरणादेव सर्वमाप्नोति नित्यशः सर्वमाप्नोति नित्यशः। ॐ नमः इति। ॐ अस्य श्री रेणुका माता तान्त्रिकमन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीरेणुका देवता लम्बीजं श्रीरेणुका माता प्रीत्यर्थं विनियोगः। ॐ रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनेभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ पं नमः मूर्ध्नि। ॐ फं नमः दक्षिणनेत्रे। ॐ बं नमः वामनेत्रे। ॐ भं नमः दक्षिणनासापुटे। ॐ मं नमः वामनासापुटे। ॐ यं नमः दक्षिणकर्णे। ॐ रं नमः वामकर्णे। ॐ लं नमः मुखे। ॐ वं नमः गुह्ये। ॐ भूर्भुवस्सवः श्रीरेणुकादेव्यै नमः सर्वाङ्गे। श्रीदेव्युवाच जमदग्निप्रियां देवीं रेणुकामेकमातरं सर्वारम्भे प्रसीदत्वं नमामि कुलदेवताम्। अशक्तानां प्रकारो वै कथ्यतां मम शङ्कर। पुरष्टरकालेषु का वा कार्या क्रिया परा। श्रीशङ्कर उवाच विना जपं विना दानं विना होमं महेश्वरे रेणुकामन्त्रसिद्धिः स्यात् नित्यं कवचपाठतः। त्रैलोक्यं विजयं नाम कवचं परमाद्भुतं सर्वसिद्धिकरं लोके सर्वराजवशङ्करं। डाकिनी भूतवेताल ब्रह्मराक्षसनाशनं पुरा देवासुरे युद्धे माहिषे लोकविग्रहे ब्रह्मणा निर्मता रक्षा साधकानां सुखाय च। मन्त्रवीर्यं समुपेतं भूतापस्मारनाशनं सर्वदेवस्य विजये सिद्धे खेचरसिद्धये दिवारात्रमधितं स्यात् रेणुकाकवचं प्रिये। वने राजगृहे युद्धे ब्रह्मराक्षसङ्कुले बन्धने गमने चैव कर्मणि राजसङ्कटे कवचास्मरणादेव सर्वं कल्याणमश्नुते। रेणुकाया महादेव्या कवचं शृणु पार्वती। यस्य स्मरणमात्रेण धर्मकामार्थभाजनं रेणुका कवचस्य स्यात् ऋषिर्ब्रह्मा विधीयते। छन्दचित्राह्वयं प्रोक्तं देवता रेणुका स्मृता। पृथिवी बीजं रमा शक्ति पुरुषार्थचतुष्टयं विनियोगो महाशानि तदा काले प्रकर्तितः। ध्यात्वा देवीं महामायां जगन्मातरमम्बिकां पूर्वकुम्भसमायुक्तां मुक्ताहारविराजितां सर्वालङ्कारसमायुक्तां स्वर्णसिंहासनस्थिता। मस्तके गुरुपादाब्जं प्रणम्यं कवचं पठेत्। इन्द्रो मां रक्षतु प्राच्यां वह्ने वह्नि सुरेश्वरे। याम्यां समयदा पातु नैऋत्यां निर्ऋतिस्तथा। पश्चिमे वरुणः पातु वायव्ये वायुदेवता। धनश्चोत्तरजय पातु ईशान्यामीश्वरो विभुः। ऊर्ध्वं ब्रह्मा सदा पातु अन्धेदः सदावतु। पञ्चाग्नौ महेश्चन्द्र वामकर्णे दशभूषितः। प्रणमं पुटितं कृत्वा तत्कृत्वा प्रणमं पुनः। समुच्चार्य ततो देवी कवचं प्रपठे तथा। ब्रह्माणि मे शिरः पातु पातु नेत्रे पातु महेश्वरे। वैष्णवी नासिकायुग्मं कर्णयो कर्णवासिनी। कण्ठं मातु महालक्ष्मीर्हृदयं चण्डभैरवे। बाहु मे बगला पातु करो महिषमर्दिनी। कराङ्गुली केशेषु नाभिं मे चर्चिकावतु। गुह्यं गुह्येश्वरी पातु उरपातु महामतिः। जानुनी जननी रागा गुल्फयोर्नारसिंहिका। वसुन्धरा सदा पातु पायात् पादाङ्गुलेषु च। रोमकोशोतमेजमञ्जा रक्तमांस्थितखण्डिके। रेणुका जननी पातु महापुरवासिनी। रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु। पूर्वं बीजं समुच्चार्य सम्पुटक्रमयो गतः। मुद्रावध्या महेशानि गोलं न्यासं समाचरेत्। ब्रह्माणि ब्रह्मभागे च शिरोधरणिधारिणी। रक्ष रक्ष महेशानि सदा मां पाहि पार्वती। भैरवी त्रिपुरा बाला वज्रा मे तारिणी परा। रक्ष रक्ष महेशानि सदा मां पाहि पार्वती। येषा मङ्गल सदा पातु पार्वती हरवल्लभा। महिषासुरहन्त्रे च विधातृवरदायिनी। मस्तके पातु मे नित्यं महाकाली प्रसीदतु। आकाशे ताडका पातु पाताले वह्निवासिनी। वामदक्षिणयोश्चापि कालिका च करालिका। धनुर्बाणधरा चैव खट्वखट्वाङ्गधारिणी। सर्वाङ्गमे सदा पातु रेणुका वरदायिनी। राम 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 रेणुके मातर भार्गवोद्धारकारिणी। राजराजकुलोद्भूते संग्रामे शत्रुसङ्कटे। जालप्यापे व्याघ्रभये तथा राजभये च। श्मशाने सङ्कटे घोरे पाहि मां परमेश्वरे। रूपं देहि यशो देहि द्विषतां नाशमेव च। प्रसादस्वाच्छुभो मातर वरदा रेणुके भव। ऐं महेशी महेश्वरी चण्डी मे भुजङ्गधारिणी शङ्खपालिके। कनककुण्डलमण्डलभाजने वपुरेदं च पूनाहि महेश्वरे। इदं कवचं देव्या रेणुकाया महेश्वरे। त्रिकालं यः पठेन्नित्यं तस्य सिद्धिः प्रजायते। ग्रहे करचन्द्रस्य च्युतिर्पूर्वमुपोषितः। शतत्रयावृत्तिरपाठान् मन्त्रसिद्धिः प्रजायते। नदी सङ्गमासाद्य नाभिमात्रोदकस्थितः। रविमण्डलमुद्वीक्ष्य जले तत्र सितां शिवां। विचिन्तमण्डले देवी कार्ये सिद्धिर्भवेद् ध्रुवं। घटं च प्रतिष्ठाप्य विभूतिस्तत्र वेशतेद। दीपं सरशपतैलेन कवचं त्रिः पठेत्तदा। भूतप्रेतपिशाचाक्ष डाकिन्यो यातु धानिका। सर्वते नाशमं यान्ति कवचस्मरणत्प्रिये। धनधान्यं यशो मेधां यत्किञ्चिद् मनसेप्सितं। कवचं स्मरणादेव सर्वमाप्नोति नित्यशः। सर्वमाप्नोति नित्यशः। ॐ नमः इति। ॐ अस्य श्री रेणुका माता तान्त्रिकमन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीरेणुका देवता लम्बीजं श्रीरेणुका माता प्रीत्यर्थं विनियोगः। ॐ रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनेभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ पं नमः मूर्ध्नि। ॐ फं नमः दक्षिणनेत्रे। ॐ बं नमः वामनेत्रे। ॐ भं नमः दक्षिणनासापुटे। ॐ मं नमः वामनासापुटे। ॐ यं नमः दक्षिणकर्णे। ॐ रं नमः वामकर्णे। ॐ लं नमः मुखे। ॐ वं नमः गुह्ये। ॐ भूर्भुवस्सवः श्रीरेणुकादेव्यै नमः सर्वाङ्गे। श्रीदेव्युवाच जमदग्निप्रियां देवीं रेणुकामेकमातरं सर्वारम्भे प्रसीदत्वं नमामि कुलदेवताम्। अशक्तानां प्रकारो वै कथ्यतां मम शङ्कर। पुरष्टरकालेषु का वा कार्या क्रिया परा। श्रीशङ्कर उवाच विना जपं विना दानं विना होमं महेश्वरे। रेणुकामन्त्रसिद्धिः स्यात् नित्यं कवचपाठतः। त्रैलोक्यं विजयं नाम कवचं परमाद्भुतं। सर्वसिद्धिकरं लोके सर्वराजवशङ्करं। डाकिनी भूतवेताल ब्रह्मराक्षसनाशनं। पुरा देवासुरे युद्धे माहिषे लोकविग्रहे। ब्रह्मणा निर्मता रक्षा साधकानां सुखाय च। मन्त्रवीर्यं समुपेतं भूतापस्मारनाशनं। सर्वदेवस्य विजये सिद्धे खेचरसिद्धये। दिवारात्रमधितं स्यात् रेणुका कवचं प्रिये। वने राजगृहे युद्धे ब्रह्मराक्षसङ्कुले। बन्धने गमने चैव कर्मणि राजसङ्कटे। कवचास्मरणादेव सर्वं कल्याणमश्नुते। रेणुकाया महादेव्या कवचं शृणु पार्वती। यस्य स्मरणमात्रेण धर्मकामार्थभाजनं। रेणुका कवचस्य स्यात् ऋषिर्ब्रह्मा विधीयते। छन्दचित्रा उभयं प्रोक्तं देवता रेणुका स्मृता। पृथिवी बीजं रमाशक्ति पुरुषार्थचतुष्टयं। विनियोगो महाशानि तदा काले प्रकर्तितः। ध्यात्वा देवीं महामायां जगन्मातरमम्बिकां। पूर्वकुम्भसमायुक्तां मुक्ताहारविराजितां। सर्वालङ्कारसमायुक्तां स्वर्णसिंहासनस्थितां। मस्तके गुरुपादाब्जं प्रणम्यं कवचं पठेत्। इन्द्रो मां रक्षतु प्राच्यां वह्ने वह्नि सुरेश्वरे। याम्यां समयदा पातु नैऋत्यां निरृतिस्तथा। पश्चिमे वरुणः पातु वायव्ये वायुदेवता। धनष्टोत्तरजय पातु ईशान्यामीश्वरो विभुः। ऊर्ध्वं ब्रह्मा सदा पातु अन्धेदः सदावतु। पञ्चाग्दो महेश्चन्द्र वामकर्णे दशभूषितः। प्रणमं पुटितं कृत्वा तत्कृत्वा प्रणमं पुनः। समुच्चार्य ततो देवी कवचं प्रपठे तथा। ब्रह्माणि मे शिरः पातु पातु नेत्रे पातु महेश्वरे। वैष्णवी नासिकायुग्मं कर्णयो कर्णवासिनी। कण्ठं मातु महालक्ष्मीर्हृदयं चण्डभैरवे। बाहु मे बगला पातु करो महिषमर्दिनी। कराङ्गुली केशेषु नाभिं मे चर्चिकावतु। गुह्यं गुह्येश्वरी पातु उरपातु महामतिः। जानुनी जननी रागा गुल्फयोर्नारसिंहिका। वसुन्धरा सदा पातु पायात् पादाङ्गुलेषु च। रोमकुशुतमेजमञ्जा रक्तमांस्थितखण्डिके। रेणुका जननी पातु महापुरवासिनी। रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु। पूर्वं बीजं समुच्चार्य सम्पुटक्रमयो गतः। मुद्रावध्या महेशानि गोलं न्यासं समाचरेत्। ब्रह्माणि ब्रह्मभागे च शिरोधरणिधारिणी रक्ष रक्ष महेशानि सदा मां पाहि पार्वती। भैरवी त्रिपुरा बाला वज्रा मे तारिणी परा रक्ष रक्ष महेशानि सदा मां पाहि पार्वती। येषा मङ्गल सदा पातु पार्वती हरवल्लभा महिषासुरहन्त्रे च विधातृवरदायिनी। मस्तके पातु मे नित्यं महाकाली प्रसीदतु। आकाशे ताडका पातु पाताले वह्निवासिनी। वामदक्षिणयोश्चापि कालिका च करालिका। धनुर्बाणधरा चैव खट्वखट्वाङ्गधारिणी। सर्वाङ्गमे सदा पातु रेणुका वरदायिनी। राम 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 रेणुके मातर भार्गवोद्धारकारिणी। राजराजकुलोद्भूते संग्रामे शत्रुसङ्कटे जालप्यापे व्याघ्रभये तथा राजभये च। श्मशाने सङ्कटे घोरे पाहि मां परमेश्वरे। रूपं देहि यशो देहि द्विषतां नाशमेव च। प्रसादस्वाच्छुभो मातर वरदारेणुके भव। ऐं महेशी महेश्वरी चण्डी मे भुजङ्गधारिणी शङ्खपालिके कनककुण्डलमण्डलभाजने वपुरेदं च पूनाहि महेश्वरे। इदं कवचं देव्या रेणुकाया महेश्वरे। त्रिकालं यः पठेन्नित्यं तस्य सिद्धिः प्रजायते। ग्रहे करचन्द्रस्य च्युतिर्पूर्वमुपोषितः। शतत्रयावृत्तिर्पाठान् मन्त्रसिद्धिः प्रजायते। नदी सङ्गमासाद्य नाभिमात्रोदकस्थितः। रविमण्डलमुद्वीक्ष्य जले तत्र सितां शिवां। विचिन्तमण्डले देवी कार्ये सिद्धिर्भवेद् ध्रुवं। घटं च प्रतिष्ठाप्य विभूतिस्तत्र वेशतेद। दीपं सरशपतेलेन कवचं त्रिः पठेत्तदा। भूतप्रेतपिशाचाक्ष डाकिन्यो यातु धानिका। सर्वते नाशमं यान्ति कवचस्मरणत्प्रिये। धनधान्यं यशो मेधां यत्किञ्चिद् मनसेप्सितं। कवचं स्मरणादेव सर्वमाप्नोति नित्यशः। सर्वमाप्नोति नित्यशः। ॐ नमः इति।